श्री गणेशाय नमः। अथ श्री सूर्य द्वादश नाम स्तोत्र। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदस्वश्च, अष्टमं च विभावसुः, नवमं दिनकरं प्रोक्तो, दशमं द्वादशात्मकः, एकादशं त्रयो मूर्तिः, द्वादशं सूर्य एव च। अथ श्री आदित्य हृदय स्तोत्र विनियोगः। ओम अस्य आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः। आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं, रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं, दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम्, उपगम्याब्रवीद् रामम् अगस्त्यो भगवांस्तदा, राम राम महाबाहो शृणु गुह्यं सनातनम्, येन सर्वान् नरीन् वत्स समरे विजयिष्यसे। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं, जयावहं जपं नित्यं अक्षयं परमं शिवं, सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं, चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं, रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं, पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं, सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः, एष देवासुरगणान् लोकान् पाति गभस्तिभिः, एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः, महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः, पितरो वसवः साध्या अश्विनौ मरुतो मनुः, वायुर्वह्निः प्रजः प्राणो ऋतुकर्ता प्रभाकरः, आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्, सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः, हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्, तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकौसुमान्, हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः, अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः, व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः, घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः, आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः, कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः, नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः, तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते, नमः पूर्वाय गिरये पश्चिमायाद्रये नमः, ज्योतिर्गणानां पतये दिनाधिपतये नमः, जयाय जयभद्राय हर्यश्वाय नमो नमः, नमो नमः सहस्रांशो आदित्याय नमो नमः, नम उग्राय वीराय सारंगाय नमो नमः, नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते, ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे, भास्वते सर्वभक्षाय रौद्राय वपुषे नमः, तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने, कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः, तप्तचामीकराभाय हरये विश्वकर्मणे, नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे, नाशयत्येष वै भूतं तमेव सृजति प्रभुः,
पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री सूर्य दिव्यकवच स्तोत्रम्। ओम अस्य श्री सूर्यनारायण दिव्यकवच स्तोत्र महामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सोमबीजां यां शक्तिः यां कीलकं श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति स्वरभुवरभूरोमिति दिग्विमोकः। अथ श्री सूर्य स्तवराज स्तोत्र विनियोगः। ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेत् भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतं
ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो वृधनश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः य एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान् श्रीसूर्यदेवार्पणमस्तु आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदस्वश्च अष्टमं च विभावसुः नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च अथ श्री आदित्यहृदय स्तोत्रम् विनियोगः ॐ अस्य आदित्यहृदयस्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् रामम् अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वहनिः प्रजः प्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्
तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविरविश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति अथ श्री सूर्य दिव्यकवच स्तोत्रम् ओम अस्य श्री सूर्यनारायण दिव्यकवच स्तोत्र महामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सोमबीजां ह्रीं शक्तिः यां कीलकं श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः
सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति स्वरभुवरभूरोमिति दिग्विमोकः। अथ श्री सूर्य स्तवराज स्तोत्र विनियोगः। ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम् ओम विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो वृधनश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः य एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान् श्रीसूर्यदेवार्पणमस्तु। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदस्वश्च अष्टमं च विभावसुः नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च। अथ श्री आदित्य हृदय स्तोत्र विनियोगः। ओम अस्य आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं
दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् रामम् अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकौसुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविरविश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा
जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री सूर्य दिव्यकवच स्तोत्र। ओम अस्य श्री सूर्यनारायण दिव्यकवच स्तोत्र महामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सोमबीजां यां शक्तिः यां कीलकं श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति स्वरभुवरभूरोमिति दिग्विमोकः। अथ श्री सूर्य स्तवराज स्तोत्र विनियोगः। ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम् ओम विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः य एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे
पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। श्रीसूर्यदेवार्पणमस्तु। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदस्वश्च अष्टमं च विभावसुः नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च। अथ श्री आदित्य हृदय स्तोत्र विनियोगः। ओम अस्य आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः। आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् रामम् अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसे। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वहनिः प्रजः प्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकौसुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय
ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति अथ श्री सूर्य दिव्यकवच स्तोत्र ओम अस्य श्री सूर्यनारायण दिव्यकवच स्तोत्र महामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सोमबीजां यां शक्तिः यां कीलकं श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पात्वरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति स्वरभुवर्भूरोमिति दिग्विमोकः अथ श्री सूर्य स्तवराज स्तोत्र विनियोगः ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता
सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो वृधनश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः य एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद् विमुक्तवान्। श्रीसूर्यदेवार्पणमस्तु। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदस्वश्च अष्टमं च विभावसुः नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। अथ श्री आदित्य हृदय स्तोत्र विनियोगः। ओम अस्य आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् रामम् अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसे आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशः
सदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकौसुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविरविश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति अथ श्री सूर्य दिव्यकवच स्तोत्रम् ओम अस्य श्री सूर्यनारायण दिव्यकवच स्तोत्र महामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सोमबीजां यां शक्तिः यां कीलकं श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्तण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो
ऊरूपात्वरुविक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति स्वरभुवरभूरोमिति दिग्विमोकः। अथ श्री सूर्य स्तवराज स्तोत्र विनियोगः। ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रथस्थं चिन्तयेत् भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम्। ओम विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो वृधनश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः य एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान्। श्रीसूर्यदेवार्पणमस्तु।